नमस्कार, दैवी कृपा चॅनलमध्ये तुम्हा सर्वांचे स्वागत असो. श्री शिवसहस्रनामावली. ॐ स्थिराय नमः। ॐ स्थाणवे नमः। ॐ प्रभवे नमः। ॐ भीमाय नमः। ॐ प्रवराय नमः। ॐ वरदाय नमः। ॐ वराय नमः। ॐ सर्वात्मने नमः। ॐ सर्वविख्याताय नमः। ॐ सर्वस्मै नमः। ॐ सर्वकराय नमः। ॐ भवाय नमः। ॐ जटिने नमः। ॐ शिखण्डिने नमः। ॐ सर्वांगाय नमः। ॐ सर्वभावनाय नमः। ॐ हराय नमः। ॐ हरिणाक्षाय नमः। ॐ सर्वभूतहराय नमः। ॐ प्रभवे नमः। ॐ प्रवृत्तये नमः। ॐ निवृत्तये नमः। ॐ नियताय नमः। ॐ शाश्वताय नमः। ॐ ध्रुवाय नमः। ॐ श्मशानवासिने नमः। ॐ भगवते नमः। ॐ खचराय नमः। ॐ गोचराय नमः। ॐ अर्दनाय नमः। ॐ अभिवाद्याय नमः। ॐ महाकर्मणे नमः। ॐ तपस्विने नमः। ॐ भूतभावनाय नमः। ॐ उन्मत्तवेषप्रश्नाय नमः। ॐ सर्वलोकप्रजापतये नमः। ॐ महारूपाय नमः। ॐ महाकायाय नमः। ॐ वृषरूपाय नमः। ॐ महायशसे नमः। ॐ महात्मने नमः। ॐ सर्वभूतात्मने नमः। ॐ विश्वरूपाय नमः। ॐ महाहनवे नमः। ॐ लोकपालाय नमः। ॐ अंतर्हितात्मने नमः। ॐ प्रसादाय नमः। ॐ हयगदर्भये नमः। ॐ पवित्राय नमः। ॐ महते नमः। ॐ नियमाय नमः। ॐ नियमाश्रिताय नमः। ॐ सर्वकर्मणे नमः। ॐ स्वयंभूताय नमः। ॐ आदये नमः। ॐ आदिकराय नमः। ॐ निधये नमः। ॐ सहस्राक्षाय नमः। ॐ विशालाक्षाय नमः। ॐ सोमाय नमः। ॐ नक्षत्रसाधकाय नमः। ॐ चंद्राय नमः। ॐ सूर्याय नमः। ॐ शनये नमः। ॐ केतवे नमः। ॐ ग्रहाय नमः। ॐ ग्रहपतये नमः। ॐ वराय नमः। ॐ अत्रये नमः। ॐ अत्र्या नमस्कर्तये नमः। ॐ मृगबाणार्पणाय नमः। ॐ अनघाय नमः। ॐ महातपसे नमः। ॐ घोरतपसे नमः। ॐ आदिनाय नमः। ॐ दीनसाधकाय नमः। ॐ संवत्सरकराय नमः। ॐ मन्त्राय नमः। ॐ प्रमाणाय नमः। ॐ परमाय तपसे नमः। ॐ योगिने नमः। ॐ योज्याय नमः। ॐ महाबीजाय नमः। ॐ महारेतसे नमः। ॐ महाबलाय नमः। ॐ सुवर्णरेतसे नमः। ॐ सर्वज्ञाय नमः। ॐ सुबीजाय नमः। ॐ बीजवाहनाय नमः। ॐ दशबाहवे नमः। ॐ अनिमिषाय नमः। ॐ नीलकण्ठाय नमः। ॐ उमापतये नमः। ॐ विश्वरूपाय नमः। ॐ स्वयं श्रेष्ठाय नमः। ॐ बलवीराय नमः। ॐ अबलोगणाय नमः। ॐ गणकत्रये नमः। ॐ गणपतये नमः। ॐ दिग्वाससे नमः। ॐ कामाय नमः। ॐ मन्त्रविदे नमः। ॐ परममन्त्राय नमः। ॐ सर्वभावकराय नमः। ॐ हराय नमः। ॐ कमण्डलूधराय नमः। ॐ धन्विने नमः। ॐ ॐ बाणहस्ताय नमः। ॐ कपालवते नमः। ॐ अशनिने नमः। ॐ शतग्निने नमः। ॐ खग्गिने नमः। ॐ पट्टिशिने नमः। ॐ आयुधीने नमः। ॐ महते नमः। ॐ स्त्रुवहस्ताय नमः। ॐ सुरूपाय नमः। ॐ तेजसे नमः। ॐ तेजस्करनिधये नमः। ॐ उष्णीषिणे नमः। ॐ स्वत्रकाय नमः। ॐ उदग्राय नमः। ॐ विनताय नमः। ॐ दीर्घाय नमः। ॐ हरिकेशाय नमः। ॐ सुतीर्थाय नमः। ॐ कृष्णाय नमः। ॐ शृङ्गालरूपाय नमः। ॐ सिद्धार्थाय नमः। ॐ मुण्डाय नमः। ॐ सर्वशुभङ्कराय नमः। ॐ अजाय नमः। ॐ बहुरूपाय नमः। ॐ गन्धधारिणे नमः। ॐ कपर्दिने नमः। ॐ ऊर्ध्वरेतसे नमः। ॐ ऊर्ध्वलिङ्गाय नमः। ॐ ऊर्ध्वशायिने नमः। ॐ नभस्थलाय नमः। ॐ त्रिजटिने नमः। ॐ चीरवाससे नमः। ॐ रुद्राय नमः। ॐ सेनापतये नमः। ॐ विभवे नमः। ॐ अहच्चराय नमः। ॐ नक्तचराय नमः। ॐ तिग्ममन्यवे नमः। ॐ सुवर्चसाय नमः। ॐ गजघ्ने नमः। ॐ दैत्यघ्ने नमः। ॐ कालाय नमः। ॐ लोकधात्रे नमः। ॐ गुणाकराय नमः। ॐ सिंहशार्दूलरूपाय नमः। ॐ आर्द्रचर्माम्बरावृताय नमः। ॐ कालयोगिने नमः। ॐ महानादाय नमः। ॐ सर्वकामाय नमः। ॐ चतुष्पथाय नमः। ॐ निशाचराय नमः। ॐ प्रेतचारिणे नमः। ॐ भूतचारिणे नमः। ॐ महेश्वराय नमः। ॐ बहुभूताय नमः। ॐ बहुधराय नमः। ॐ स्वभावने नमः। ॐ अमिताय नमः। ॐ गतये नमः। ॐ नृत्यप्रियाय नमः। ॐ नित्यनर्ताय नमः। ॐ नर्तकाय नमः। ॐ सर्वलालसाय नमः। ॐ घोराय नमः। ॐ महातपसे नमः। ॐ पाशाय नमः। ॐ नित्याय नमः। ॐ गिरिरुहाय नमः। ॐ नभसे नमः। ॐ सहस्रहस्ताय नमः। ॐ विजयाय नमः। ॐ व्यवसायाय नमः। ॐ अतन्त्रिताय नमः। ॐ अधर्षणाय नमः। ॐ दर्शनात्मने नमः। ॐ यज्ञघ्ने नमः। ॐ कामनाशकाय नमः। ॐ दक्षयागापहारिणे नमः। ॐ सुसहाय नमः। ॐ मध्यमाय नमः। ॐ तेजोपहारिणे नमः। ॐ बलघ्ने नमः। ॐ मुदिताय नमः। ॐ अर्थाय नमः। ॐ अजिताय नमः। ॐ अवराय नमः। ॐ गम्भीरघोषाय नमः। ॐ गम्भीराय नमः। ॐ गम्भीरबलवाहनाय नमः। ॐ न्यग्रोधरूपाय नमः। ॐ न्यग्रोधाय नमः। ॐ वृक्षकर्णस्थितये नमः। ॐ विभवे नमः। ॐ सुतीक्ष्णदशनाय नमः। ॐ महाकायाय नमः। ॐ महाननाय नमः। ॐ विश्वक्सेनाय नमः। ॐ हरये नमः। ॐ यज्ञाय नमः। ॐ संयुङ्गापीडवाहनाय नमः। ॐ तीक्ष्णतापाय नमः। ॐ हर्यश्वाय नमः। ॐ सहायाय नमः। ॐ कर्मकालवीदे नमः। ॐ विष्णुप्रसादिताय नमः। ॐ यज्ञाय नमः। ॐ समुद्राय नमः। ॐ वडवामुखाय नमः। ॐ हुताशनसहायाय नमः। ॐ प्रशान्तात्मने नमः। ॐ हुताशनाय नमः। ॐ उग्रतेजसे नमः। ॐ महातेजसे नमः। ॐ जन्याय नमः। ॐ विजयकालवीदे नमः। ॐ ज्योतिषामयनाय नमः। ॐ सिद्धये नमः। ॐ सर्वविग्रहाय नमः। ॐ शिखिने नमः। ॐ मुण्डिने नमः। ॐ जटिने नमः। ॐ ज्वालिने नमः। ॐ मूर्तिजाय नमः। ॐ ऊर्ध्वगाय नमः। ॐ बलिने नमः। ॐ वेणविने नमः। ॐ पणविने नमः। ॐ तारिणे नमः। ॐ खलिने नमः। ॐ कालकटङ्काय नमः। ॐ नक्षत्रविग्रहमतये नमः। ॐ गुणबुद्धये नमः। ॐ ललाय नमः। ॐ अगमाय नमः। ॐ प्रजापतये नमः। ॐ विश्वबाहवे नमः। ॐ विभागाय नमः। ॐ सर्वगाय नमः। ॐ अमुखाय नमः। ॐ विमोचनाय नमः। ॐ सुसरणाय नमः। ॐ हिरण्यकवचोद्भवाय नमः। ॐ मेढ्रजाय नमः। ॐ बलचारिणे नमः। ॐ महीचारिणे नमः। ॐ स्तोताय नमः। ॐ सर्वतुर्यनिनादिने नमः। ॐ सर्वतोद्यपरिग्रहाय नमः। ॐ व्यालरूपाय नमः। ॐ गुहावासिने नमः। ॐ गुहाय नमः। ॐ मालिने नमः। ॐ तरङ्गविदे नमः। ॐ त्रिदशाय नमः। ॐ त्रिकालदृशे नमः। ॐ कर्म सर्वबन्धविमोचनाय नमः। ॐ असुरेन्द्राणां बन्धनाय नमः। ॐ युधि शत्रुविनाशनाय नमः। ॐ सांख्यप्रसादाय नमः। ॐ दुर्वाससे नमः। ॐ सर्वसाधुनिषेविताय नमः। ॐ प्रस्कन्दनाय नमः। ॐ विभागज्ञाय नमः। ॐ अतुल्याय नमः। ॐ यज्ञविभागविदे नमः। ॐ सर्ववासाय नमः। ॐ सर्वचारिणे नमः। ॐ दुर्वाससे नमः। ॐ वासवाय नमः। ॐ अमराय नमः। ॐ हैमाय नमः। ॐ हेमकराय नमः। ॐ अयज्ञाय नमः। ॐ सर्वधारिणे नमः। ॐ धरोत्तमाय नमः। ॐ लोहिताक्षाय नमः। ॐ महाक्षाय नमः। ॐ विजयाक्षाय नमः। ॐ विशारदाय नमः। ॐ संग्रहाय नमः। ॐ निग्रहाय नमः। ॐ कर्त्रे नमः। ॐ सर्पचिरनिवासनाय नमः। ॐ मुख्याय नमः। ॐ अमुख्याय नमः। ॐ देहाय नमः। ॐ काहलये नमः। ॐ सर्वकामदाय नमः। ॐ सर्वकालप्रसादये नमः। ॐ सुबलाय नमः। ॐ बलरूपदृशे नमः। ॐ सर्वकामवराय नमः। ॐ सर्वदाय नमः। ॐ सर्वतोमुखाय नमः। ॐ आकाशनिर्विरूपाय नमः। ॐ निपातिने नमः। ॐ अवशाय नमः। ॐ खगाय नमः। ॐ रौद्ररूपाय नमः। ॐ अंशवे नमः। ॐ आदित्याय नमः। ॐ भङ्गुरशमये नमः। ॐ सुवर्चसिने नमः। ॐ वसुवेगाय नमः। ॐ महावेगाय नमः। ॐ मनोवेगाय नमः। ॐ निशाचराय नमः। ॐ सर्ववासिने नमः। ॐ श्रियावासिने नमः। ॐ उपदेशकराय नमः। ॐ अकाराय नमः। ॐ मुनये नमः। ॐ आत्मनिरालोकाय नमः। ॐ संभग्नाय नमः। ॐ सहस्रदाय नमः। ॐ पक्षिणे नमः। ॐ पक्षरूपाय नमः। ॐ अतिदीप्ताय नमः। ॐ विशाम्पतये नमः। ॐ उन्मादाय नमः। ॐ मदनाय नमः। ॐ कामाय नमः। ॐ अश्वत्थाय नमः। ॐ अर्थकराय नमः। ॐ यशसे नमः। ॐ वामदेवाय नमः। ॐ वामाय नमः। ॐ प्राचे नमः। ॐ दक्षिणाय नमः। ॐ वामनाय नमः। ॐ सिद्धयोगिने नमः। ॐ महर्षये नमः। ॐ सिद्धार्थाय नमः। ॐ सिद्धसाधकाय नमः। ॐ भिक्षवे नमः। ॐ भिक्षुरूपाय नमः। ॐ विपणाय नमः। ॐ मृदवे नमः। ॐ अव्ययाय नमः। ॐ महासेनाय नमः। ॐ विशाखाय नमः। ॐ षष्टिभागाय नमः। ॐ गवापतये नमः। ॐ वज्रहस्ताय नमः। ॐ विषकम्बिने नमः। ॐ चमुस्तम्भनाय नमः। ॐ वृत्तावृत्तकराय नमः। ॐ तालाय नमः। ॐ मधवे नमः। ॐ मधुकलोचनाय नमः। ॐ वाचस्पत्याय नमः। ॐ वाजसनाय नमः। ॐ नित्यमाश्रमपूजिताय नमः। ॐ ब्रह्मचारिणे नमः। ॐ लोकचारिणे नमः। ॐ सर्वचारिणे नमः। ॐ विचारविदे नमः। ॐ ईशानाय नमः। ॐ ईश्वराय नमः। ॐ कालाय नमः। ॐ निशाचारिणे नमः। ॐ पिनाकवते नमः। ॐ निमित्तस्थाय नमः। ॐ निमित्ताय नमः। ॐ नन्दये नमः। ॐ नन्दिकराय नमः। ॐ हरये नमः। ॐ नन्दीश्वराय नमः। ॐ नन्दिने नमः। ॐ नन्दनाय नमः। ॐ नन्दिवर्धनाय नमः। ॐ भगहारिणे नमः। ॐ निहन्त्रे नमः। ॐ कालाय नमः। ॐ ब्रह्मणे नमः। ॐ पीतामहाय नमः। ॐ चतुर्मुखाय नमः। ॐ महालिंगाय नमः। ॐ चारुलिंगाय नमः। ॐ लिंगाध्यक्षाय नमः। ॐ सुराध्यक्षाय नमः। ॐ योगाध्यक्षाय नमः। ॐ योगावहाय नमः। ॐ बीजाध्यक्षाय नमः। ॐ बीजकर्त्रे नमः। ॐ अध्यात्मानुगताय नमः। ॐ बलाय नमः। ॐ इतिहासाय नमः। ॐ संकल्पाय नमः। ॐ गौतमाय नमः। ॐ निशाकराय नमः। ॐ दम्भाय नमः। ॐ अदम्भाय नमः। ॐ वैदम्भाय नमः। ॐ वश्याय नमः। ॐ वशकराय नमः। ॐ कलये नमः। ॐ लोककर्त्रै नमः। ॐ पशुपतये नमः। ॐ महाकर्त्रै नमः। ॐ अनौषधाय नमः। ॐ अक्षराय नमः। ॐ परमब्रह्मणे नमः। ॐ बलवते नमः। ॐ शक्राय नमः। ॐ नीतये नमः। ॐ अनीतये नमः। ॐ शुद्धात्मने नमः। ॐ शुद्धाय नमः। ॐ मान्याय नमः। ॐ गतागताय नमः। ॐ बहुप्रसादाय नमः। ॐ सुस्वप्नाय नमः। ॐ दर्पणाय नमः। ॐ अमित्रजिते नमः। ॐ वेदकाराय नमः। ॐ मन्त्रकाराय नमः। ॐ विदुषे नमः। ॐ समरमर्दनाय नमः। ॐ महामेघनिवासिने नमः। ॐ महाघोराय नमः। ॐ वशीरे नमः। ओंकाराय नमः। ॐ अग्निज्वालाय नमः। ॐ महाज्वालाय नमः। ॐ अतिध्रुमाय नमः। ॐ हूताय नमः। ॐ भविष्ये नमः। ॐ वृषणाय नमः। ॐ शंकराय नमः। ॐ नित्यवर्चस्विने नमः। ॐ धूमकेतनाय नमः। ॐ नीलाय नमः। ॐ अंगलुब्धाय नमः। ॐ शोभनाय नमः। ॐ निरवग्रहाय नमः। ॐ स्वस्तिदाय नमः। ॐ स्वस्तिभावाय नमः। ॐ भागिने नमः। ॐ भागकराय नमः। ॐ लघवे नमः। ॐ उत्संगाय नमः। ॐ महांगाय नमः। ॐ महागर्भपरायणाय नमः। ॐ कृष्णवर्णाय नमः। ॐ सुवर्णाय नमः। ॐ सर्वदेहिनामिन्द्राय नमः। ॐ महापादाय नमः। ॐ महाहस्ताय नमः। ॐ महाकायाय नमः। ॐ महायशसे नमः। ॐ महामुद्रै नमः। ॐ महामात्राय नमः। ॐ महानेत्राय नमः। ॐ निशालयाय नमः। ॐ महान्तकाय नमः। ॐ महाकर्णाय नमः। ॐ महोष्टाय नमः। ॐ महाहनवे नमः। ॐ महानासाय नमः। ॐ महाकम्पवे नमः। ॐ महाग्रीवाय नमः। ॐ श्मशानभाजे नमः। ॐ महावक्षसे नमः। ॐ महोरस्काय नमः। ॐ अन्तरात्मने नमः। ॐ मृगालयाय नमः। ॐ लम्बनाय नमः। ॐ लम्बितोष्टाय नमः। ॐ महामायाय नमः। ॐ पयोनिधये नमः। ॐ महादन्ताय नमः। ॐ महाद्रष्टाय नमः। ॐ महाजिह्वाय नमः। ॐ महामुखाय नमः। ॐ महानखाय नमः। ॐ महारोम्णे नमः। ॐ महाकोशाय नमः। ॐ महाजटाय नमः। ॐ प्रसन्नाय नमः। ॐ प्रसादाय नमः। ॐ प्रत्ययाय नमः। ॐ गिरिसाधनाय नमः। ॐ स्नेहनाय नमः। ॐ अस्नेहनाय नमः। ॐ अजिताय नमः। ॐ महामुनये नमः। ॐ वृक्षाकाराय नमः। ॐ वृक्षकेतवे नमः। ॐ अनलाय नमः। ॐ वायुवाहनाय नमः। ॐ गण्डलिने नमः। ॐ मेरुधाम्ने नमः। ॐ देवाधिपतये नमः। ॐ अथर्वशीर्षाय नमः। ॐ सामास्याय नमः। ॐ ऋक्सहस्रामितेक्षणाय नमः। ॐ यजुःपादभुजाय नमः। ॐ गुह्याय नमः। ॐ प्रकाशाय नमः। ॐ जग्गमाय नमः। ॐ अमोघार्थाय नमः। ॐ प्रसादाय नमः। ॐ अभिगमयाय नमः। ॐ सुदर्शनाय नमः। ॐ उपकाराय नमः। ॐ प्रियाय नमः। ॐ सर्वस्मै नमः। ॐ कनकाय नमः। ॐ काञ्चनश्चवये नमः। ॐ नाभये नमः। ॐ नन्दीकराय नमः। ॐ भावाय नमः। ॐ पुष्करस्तपतये नमः। ॐ स्थिराय नमः। ॐ द्वादशाय नमः। ॐ त्रासनाय नमः। ॐ आद्याय नमः। ॐ यज्ञाय नमः। ॐ यज्ञसमाहिताय नमः। ॐ नक्ताय नमः। ॐ कलये नमः। ॐ कालाय नमः। ॐ मकराय नमः। ॐ कालपूजिताय नमः। ॐ सगणाय नमः। ॐ गणकाराय नमः। ॐ भूतवाहनसारथये नमः। ॐ भस्मशयाय नमः। ॐ भस्मगोप्त्रे नमः। ॐ भस्मभूताय नमः। ॐ तरवे नमः। ॐ गणाय नमः। ॐ लोकपालाय नमः। ॐ अलोकाय नमः। ॐ महात्मने नमः। ॐ सर्वपूजिताय नमः। ॐ शुक्लाय नमः। ॐ त्रिशुक्लाय नमः। ॐ सम्पन्नाय नमः। ॐ शुचये नमः। ॐ भूतनिषेविताय नमः। ॐ आश्रमस्थाय नमः। ॐ क्रियावस्थाय नमः। ॐ विश्वकर्ममतये नमः। ॐ वराय नमः। ॐ विशालशाखाय नमः। ॐ ताम्रोष्टाय नमः। ॐ अम्बुजालाय नमः। ॐ सुनिश्चलाय नमः। ॐ कपिलाय नमः। ॐ कपीशाय नमः। ॐ शुक्लाय नमः। ॐ आयुषे नमः। ॐ परस्मै नमः। ॐ अपरस्मै नमः। ॐ गन्धर्वाय नमः। ॐ अदितये नमः। ॐ दाक्षाय नमः। ॐ सुवेद्येयाय नमः। ॐ सुशारदाय नमः। ॐ परश्वधायुधाय नमः। ॐ देवाय नमः। ॐ अनुकारणे नमः। ॐ सुभातवादय नमः। ॐ तुम्बवीणाय नमः। ॐ महाक्रोधाय नमः। ॐ ऊर्ध्वरेतसे नमः। ॐ जलेशयाय नमः। ॐ उग्राय नमः। ॐ वंशकराय नमः। ॐ वंशाय नमः। ॐ वंशनादाय नमः। ॐ अनिन्दिताय नमः। ॐ सर्वांगरूपाय नमः। ॐ मायाविने नमः। ॐ सुहृदे नमः। ॐ अनिलाय नमः। ॐ अनलाय नमः। ॐ बन्धनाय नमः। ॐ बन्धकर्त्रे नमः। ॐ सुबन्धन विमोचनाय नमः। ॐ सयज्ञारये नमः। ॐ सकामारये नमः। ॐ महाद्रष्टाय नमः। ॐ महायुधाय नमः। ॐ बहुधानिन्दिताय नमः। ॐ शर्वाय नमः। ॐ शंकराय नमः। ॐ अदनाय नमः। ॐ अमरेशाय नमः। ॐ महादेवाय नमः। ॐ विश्वदेवाय नमः। ॐ सुरारिग्ने नमः। ॐ अहिर्बुध्न्याय नमः। ॐ अनिलाभाय नमः। ॐ चेकितानाय नमः। ॐ अभिषे नमः। ॐ अजैकपदे नमः। ॐ कापालिने नमः। ॐ त्रिशङ्कवे नमः। ॐ अजिताय नमः। ॐ शिवाय नमः। ॐ धन्वन्तरये नमः। ॐ धूमकेतवे नमः। ॐ स्कन्दाय नमः। ॐ वैश्रवणाय नमः। ॐ धात्रे नमः। ॐ शक्राय नमः। ॐ विष्णवे नमः। ॐ मित्राय नमः। ॐ त्वष्ट्रे नमः। ॐ ध्रुवाय नमः। ॐ धराय नमः। ॐ प्रभावाय नमः। ॐ सर्वगाय वायवे नमः। ॐ अर्यम्णे नमः। ॐ सवित्रे नमः। ॐ रवये नमः। ॐ शक्वे नमः। ॐ विधात्रे नमः। ॐ मान्धात्रे नमः। ॐ भूतभावनाय नमः। ॐ विभवे नमः। ॐ वर्णविभाविने नमः। ॐ सर्वकामगुणावहाय नमः। ॐ पद्मनाभाय नमः। ॐ महागर्भाय नमः। ॐ चन्द्रवक्राय नमः। ॐ अनिलाय नमः। ॐ अनलाय नमः। ॐ बलवते नमः। ॐ उपशान्ताय नमः। ॐ पुराणाय नमः। ॐ पुण्यचक्षुरणे नमः। ॐ कुरुकत्रै नमः। ॐ कुरुवासिने नमः। ॐ कुरुभूताय नमः। ॐ गुणौषधाय नमः। ॐ सर्वाशयाय नमः। ॐ दर्भचारिणे नमः। ॐ सर्वेषां प्राणिनां पतये नमः। ॐ देवदेवाय नमः। ॐ सुखासक्ताय नमः। ॐ सते नमः। ॐ असते नमः। ॐ सर्वरत्नविदे नमः। ॐ कैलासगिरिवासिने नमः। ॐ हिमवद्गिरि संश्रयाय नमः। ॐ कूलहारिणे नमः। ॐ कूलकत्रै नमः। ॐ बहुविद्याय नमः। ॐ बहुप्रदाय नमः। ॐ वणीजाय नमः। ॐ वर्धकिने नमः। ॐ वृक्षाय नमः। ॐ बकुलाय नमः। ॐ चन्दनाय नमः। ॐ छदाय नमः। ॐ सारग्रीवाय नमः। ॐ महाजत्रवे नमः। ॐ अलोलाय नमः। ॐ महौषधाय नमः। ॐ सिद्धार्थकारिणे नमः। ॐ सिद्धार्थाय नमः। ॐ छन्दोव्याकरणोत्तराय नमः। ॐ सिंहनादाय नमः। ॐ सिंहद्रष्ट्राय नमः। ॐ सिंहगाय नमः। ॐ सिंहवाहनाय नमः। ॐ प्रभावात्मने नमः। ॐ जगत्कालस्थालाय नमः। ॐ लोकहिताय नमः। ॐ तरवे नमः। ॐ सारंगाय नमः। ॐ नवचक्रांगाय नमः। ॐ केतुमालिने नमः। ॐ स्वभावनाय नमः। ॐ भूतालयाय नमः। ॐ भूतपतये नमः। ॐ अहोरात्राय नमः। ॐ अनिन्दिताय नमः। ॐ सर्वभूतानां वाहित्रे नमः। ॐ सर्वभूतानां निलयाय नमः। ॐ विभवे नमः। ॐ भवाय नमः। ॐ अमोघाय नमः। ॐ संयत्ताय नमः। ॐ अश्वाय नमः। ॐ भोजनाय नमः। ॐ प्राणधारणाय नमः। ॐ धृतिमते नमः। ॐ मतिमते नमः। ॐ दक्षाय नमः। ॐ सत्कृताय नमः। ॐ योगाधीपाय नमः। ॐ गोपालये नमः। ॐ गोपतये नमः। ॐ ग्रामाय नमः। ॐ गोचर्मवसनाय नमः। ॐ हरये नमः। ॐ हिरण्यबाहवे नमः। ॐ प्रवेशिनां गुहापालाय नमः। ॐ प्रकृष्टारये नमः। ॐ महाहर्षाय नमः। ॐ जीतकामाय नमः। ॐ जितेन्द्रियाय नमः। ॐ गान्धाराय नमः। ॐ सुवासाय नमः। ॐ तपसक्ताय नमः। ॐ रतये नमः। ॐ नराय नमः। ॐ महागीताय नमः। ॐ महानृत्याय नमः। ॐ अप्सरोगणसेविताय नमः। ॐ महाकेतवे नमः। ॐ महाधातवे नमः। ॐ नैकेसानुचराय नमः। ॐ चलाय नमः। ॐ वादिवेदनीयाय नमः। ॐ आदेशाय नमः। ॐ सर्वगन्धसुखावहाय नमः। ॐ तोरणाय नमः। ॐ तारणाय नमः। ॐ वाताय नमः। ॐ परिद्धै नमः। ॐ पतिखेचराय नमः। ॐ संयोगवर्धनाय नमः। ॐ वृद्धाय नमः। ॐ अतिवृद्धाय नमः। ॐ गुणाधिकाय नमः। ॐ नित्याय आत्मसहायाय नमः। ॐ देवासुरपतये नमः। ॐ वपतये नमः। ॐ युक्ताय नमः। ॐ युक्तबाहवे नमः। ॐ देवाय दिविसुपवर्णाय नमः। ॐ आषाढाय नमः। ॐ सुषाढाय नमः। ॐ ध्रुवाय नमः। ॐ हरिणाय नमः। ॐ हराय नमः। ॐ आवर्तमानेभ्यो वपुषे नमः। ॐ वसुश्रेष्ठाय नमः। ॐ महापथाय नमः। ॐ विमर्शाय शिरोहारिणे नमः। ॐ सर्वलक्षणलक्षिताय नमः। ॐ अक्षाय रथयोगिने नमः। ॐ सर्वयोगिने नमः। ॐ महाबलाय नमः। ॐ सामान्मयाय नमः। ॐ असामान्याय नमः। ॐ तीर्थदेवाय नमः। ॐ महारथाय नमः। ॐ निर्जीवाय नमः। ॐ जीवनाय नमः। ॐ मन्त्राय नमः। ॐ शुभाक्षाय नमः। ॐ बहुकर्कशाय नमः। ॐ रत्नप्रभूताय नमः। ॐ रत्नांगाय नमः। ॐ महार्णवनिपानविदे नमः। ॐ मूलाय नमः। ॐ विशालाय नमः। ॐ अमृताय नमः। ॐ व्यक्ताव्यक्ताय नमः। ॐ तपोनिधये नमः। ॐ आरोहणाय नमः। ॐ अधिरोहाय नमः। ॐ शीलधारिणे नमः। ॐ महायशसे नमः। ॐ सेनाकल्पाय नमः। ॐ महाकल्पाय नमः। ॐ योगाय नमः। ॐ योगकराय नमः। ॐ हरये नमः। ॐ योगरूपाय नमः। ॐ महारूपाय नमः। ॐ महानागहनाय नमः। ॐ अवधाय नमः। ॐ न्यायनिरूपणाय नमः। ॐ पादाय नमः। ॐ पंडिताय नमः। ॐ अचलोपमाय नमः। ॐ बहुमालाय नमः। ॐ महामालाय नमः। ॐ शशिने हरसुलोचनाय नमः। ॐ विस्ताराय लवणाय उपाय नमः। ॐ त्रियुगाय नमः। ॐ सफलोदयाय नमः। ॐ त्रिलोचनाय नमः। ॐ विषण्णागाय नमः। ॐ मणिविद्धाय नमः। ॐ जटाधराय नमः। ॐ विन्दवे नमः। ॐ विसर्गाय नमः। ॐ सुमुखाय नमः। ॐ शराय नमः। ॐ सर्वायुधाय नमः। ॐ साहाय नमः। ॐ निवेदनाय नमः। ॐ सुखाजाताय नमः। ॐ सुगन्धाराय नमः। ॐ महाधनुषे नमः। ॐ भगवते गन्धपाणिने नमः। ॐ सर्वकर्मणामुत्थानाय नमः। ॐ मन्थानाय बहुलाय वायवे नमः। ॐ सकलाय नमः। ॐ सर्वलोचनाय नमः। ॐ तलस्थानाय नमः। ॐ करस्तारिणे नमः। ॐ ऊर्ध्वसंवहनाय नमः। ॐ महते नमः। ॐ छत्राय नमः। ॐ सुच्छत्राय नमः। ॐ विख्यातलोकाय नमः। ॐ सर्वाश्रयाय क्रमाय नमः। ॐ मुण्डाय नमः। ॐ विरूपाय नमः। ॐ विकृताय नमः। ॐ दण्डिने नमः। ॐ कुण्डिने नमः। ॐ विकुर्वणाय नमः। ॐ हर्यक्षाय नमः। ॐ ककुभाय नमः। ॐ वज्रिणे नमः। ॐ शतजिह्वाय नमः। ॐ सहस्रपादे सहस्रमूर्ध्ने नमः। ॐ देवेन्द्राय नमः। ॐ सर्वदेवमयाय नमः। ॐ गुरवे नमः। ॐ सहस्रबाहवे नमः। ॐ सर्वांगाय नमः। ॐ शरण्याय नमः। ॐ सर्वलोककृते नमः। ॐ पवित्राय नमः। ॐ त्रिककौमन्त्राय नमः। ॐ कनिष्ठाय नमः। ॐ कृष्णपिङ्गलाय नमः। ॐ ब्रह्मदण्डविनिर्मात्रे नमः। ॐ शतग्निपाशशक्तिमते नमः। ॐ पद्मगर्भाय नमः। ॐ महागर्भाय नमः। ॐ ब्रह्मगर्भाय नमः। ॐ जलद्भवाय नमः। ॐ गवस्सये नमः। ॐ ब्रह्मकृते नमः। ॐ ब्रह्मिणे नमः। ॐ ब्रह्मविदे नमः। ॐ ब्राह्मणाय नमः। ॐ गतये नमः। ॐ अनन्तरूपाय नमः। ॐ नैकात्मने नमः। ॐ स्वयंभुवाय तिगन्मतेजसे नमः। ॐ ऊर्ध्वगात्मने नमः। ॐ पशुपतये नमः। ॐ वातर्हंसे नमः। ॐ मनोजवाय नमः। ॐ चन्दनीरे नमः। ॐ पद्मनालाग्राय नमः। ॐ सुरभ्युत्तरायणाय नमः। ॐ नराय नमः। ॐ कर्णिकारमहास्त्रगुर्ये नमः। ॐ नीलमौलये नमः। ॐ पिनाकधृते नमः। ॐ उमापतये नमः। ॐ उमाकान्ताय नमः। ॐ जाह्नवीधूते नमः। ॐ उमाधवाय नमः। ॐ वराय वराहाय नमः। ॐ वरदाय नमः। ॐ वरेण्याय नमः। ॐ सुमहास्वनाय नमः। ॐ महाप्रसादाय नमः। ॐ दमनाय नमः। ॐ शत्रुघ्ने नमः। ॐ श्वेतपिङ्गलाय नमः। ॐ पीतात्मने नमः। ॐ परमात्मने नमः। ॐ प्रयतात्मने नमः। ॐ प्रधानधृते नमः। ॐ सर्वपार्श्वमुखाय नमः। ॐ द्रक्षाय नमः। ॐ धर्मसाधारणाय वराय नमः। ॐ चराचरात्मने नमः। ॐ सूक्ष्मात्मने नमः। ॐ अमृताय गोवृषेश्वराय नमः। ॐ साध्यर्षये नमः। ॐ आदित्याय वसवे नमः। ॐ विवस्वते सवितामृताय नमः। ॐ व्यासाय नमः। ॐ सुसक्षेपाय विस्तराय सर्गाय नमः। ॐ पर्ययाय नराय नमः। ॐ ऋतवे नमः। ॐ संवत्सराय नमः। ॐ मासाय नमः। ॐ पक्षाय नमः। ॐ संख्यासमापनाय नमः। ॐ कलाभ्यो नमः। ॐ काष्ठाभ्यो नमः। ॐ नवेभ्यो नमः। ॐ मात्राभ्यो नमः। ॐ मुहूर्तार्हक्षप्याभ्यो नमः। ॐ क्षणेभ्यो नमः। ॐ विश्वेक्षेत्राय नमः। ॐ प्रजाविजाय नमः। ॐ लिंगाय नमः। ॐ आद्याय निर्गमाय नमः। ॐ सते नमः। ॐ असते नमः। ॐ व्यक्त्याय नमः। ॐ अव्यक्त्याय नमः। ॐ पित्रे नमः। ॐ मात्रे नमः। ॐ पितामहाय नमः। ॐ स्वर्गद्वाराय नमः। ॐ प्रजाद्वाराय नमः। ॐ मोक्षद्वाराय नमः। ॐ त्रिविष्टपाय नमः। ॐ निर्वाणाय नमः। ॐ लादनाय नमः। ॐ ब्रह्मलोकाय नमः। ॐ परस्यै गतये नमः। ॐ देवासुरविनिमात्रे नमः। ॐ देवासुरपरायणाय नमः। ॐ देवासुरगुरवे नमः। ॐ देवाय नमः। ॐ देवासुरनमस्कृताय नमः। ॐ देवासुरमहामात्राय नमः। ॐ देवासुरगणाश्रयाय नमः। ॐ देवासुरगणाध्यक्षाय नमः। ॐ देवासुरगणागणे नमः। ॐ देवातिदेवाय नमः। ॐ देवर्षये नमः। ॐ देवासुरवरप्रदाय नमः। ॐ देवासुरेश्वराय नमः। ॐ विश्वस्वै नमः। ॐ देवासुरमहेश्वराय नमः। ॐ सर्वदेवमयाय नमः। ॐ अचिन्त्याय नमः। ॐ देवतात्मने नमः। ॐ आत्मसंभवाय नमः। ॐ उद्वित्ते नमः। ॐ त्रिविक्रमाय नमः। ॐ वैद्याय नमः। ॐ विरजसे नमः। ॐ निरजसे नमः। ॐ अमराय नमः। ॐ इड्याय नमः। ॐ हस्तीश्वराय नमः। ॐ व्याघ्राय नमः। ॐ देवसिंहाय नमः। ॐ नरर्षभाय नमः। ॐ विभूताय नमः। ॐ अग्रवराय नमः। ॐ सूक्ष्माय नमः। ॐ सर्वदेवाय नमः। ॐ तपोमयाय नमः। ॐ सुयुक्ताय नमः। ॐ शोभनाय नमः। ॐ वज्रणे नमः। ॐ प्रासानां प्रभवाय नमः। ॐ अव्ययाय नमः। ॐ गुहाय नमः। ॐ कान्ताय नमः। ॐ निजाय सर्गाय नमः। ॐ पवित्राय नमः। ॐ सर्वपावनाय नमः। ॐ शृङ्गिणे नमः। ॐ शृङ्गप्रियाय नमः। ॐ बभ्रवे नमः। ॐ राजराजाय नमः। ॐ निरामयाय नमः। ॐ अभिरामाय नमः। ॐ सुरगणाय नमः। ॐ विरामाय नमः। ॐ सर्वसाधनाय नमः। ॐ ललाटाक्षाय नमः। ॐ विश्वदेवाय नमः। ॐ हरिणाय नमः। ॐ ब्रह्मवर्चस्वे नमः। ॐ स्थावराणां पतये नमः। ॐ यमेन्द्रियवर्धनाय नमः। ॐ सिद्धार्थाय नमः। ॐ सिद्धभूतार्थाय नमः। ॐ अचिन्त्याय नमः। ॐ सत्यव्रताय नमः। ॐ शुचये नमः। ॐ व्रताधिपाय नमः। ॐ परस्मै नमः। ॐ ब्रह्मणे नमः। ॐ भक्तानां परमायै गतये नमः। ॐ विमुक्ताय नमः। ॐ मुक्ततेजसे नमः। ॐ श्रीमते नमः। ॐ श्रीवर्धनाय नमः। ॐ जगते नमः। जर तुम्ही चॅनलवर नवीन असाल तर चॅनलला सबस्क्राईब करा। व्हिडिओ आवडला तर लाईक करा, शेअर करा आणि कमेंट करा आणि नोटिफिकेशनची बेल दाबा, जेणेकरून माझे व्हिडिओ अपलोड होताच तुम्हाला नोटिफिकेशन मिळेल।